कृपणता। शिवपुरग्रामे शिवशरणः नाम कश्चन वणिक् आसीत्। सः ग्रामे वसति स्म, किन्तु तस्य आपणः आसीत् नगरे। सः धनसम्पादनं तु जानाति स्म, न तु व्ययम्। कदाचित् सः चिन्तयति स्म नगरे वासः एव वरम् इति, किन्तु नगरे वासः अधिकव्ययाय इति तं विचारं सः परित्यक्तवान्। व्ययविषये जागरूकता वोढव्या इति पत्नीं राधां स्मारयन् सः वदति स्म, बुभुक्षानिवारणाय यावत् आवश्यकं तावत् एव सेवनीयम्। जिह्वाचापलार्थम् आहारः न सेवनीयः इति। अतः राधा प्रतिदिनम् अतिसामान्यभोजनम् एव सज्जीकरोति स्म। पर्वदिने अपि गृहे विशेषपाकः, क्षीर, दधि, शाकादयः वा विरलतया एव दृश्यन्ते स्म। राधा विवाहात् पूर्वं तु प्रतिदिनं रुचिकरं भोजनं, मधुरभक्ष्याणां सेवनं च करोति स्म। रुचिकरपाकं विना दिनयापनं कष्टाय भवति स्म राधाय। अतः सा चिन्तितवती, पतिः दिने गृहे न भवति, तदा मया अपेक्षितः पाकः कर्तुं शक्यते इति। एतदनुगुणं सा प्रतिदिनं पत्युः अनुपस्थितौ विविधभक्ष्याणि कृत्वा खादितुम् उद्युक्ता अभवत्। पतिः कुपितः भवेत् इति विचिन्त्य सा तं किमपि न उक्तवती एव। एकदा रात्रौ शिवशरणः यदा गृहं प्रत्यागतः, तदा प्रतिवेशी तम् अवदत्, अद्य मम गृहे पूजाकार्यक्रमः आसीत्, भवान् आगत्य प्रसादं स्वीकृत्य गच्छतु। किन्तु राधावर्यायाः मधुरभक्ष्यस्य यावती रुचिः, तावती रुचिः मम गृहस्य प्रसादभक्ष्यस्य न भवति इति। एतावत् उक्त्वा सः शिवशरणाय द्वित्राणि मधुरभक्ष्याणि दत्तवान्। मम पत्नी सामान्यपाकमेव जानाति, न तु मधुरभक्ष्याणि इति अवदत् शिवशरणः। मित्र, किमुच्यते भवता? सा सर्वविधानि भक्ष्याणि कर्तुं शक्नोति। तया क्रियमाणस्य पाकस्य गन्धस्य आघ्राणात् एव तत् ज्ञायते। यदा भवद्गृहात् आगतः पाकगन्धः आघ्रायते, तदा अहं पत्नीं वदामि, भवती राधातः पाककौशलं जानातु इति अवदत् प्रतिवेशी। एतत् श्रुत्वा शिवशरणः आश्चर्यचकितः, तथापि सः तदा किमपि न उक्तवान्, मौनेन गृहं गतवान्। सः प्रत्यक्षदर्शनात् एव वस्तुस्थितिम् अवगन्तुम् इष्टवान्। अतः सः अनन्तरदिने प्रातः यथापूर्वं गृहं निर्गतवान्, किन्तु नगरम् आगत्वा गृहस्य पृष्ठद्वारतः विना शब्दं प्रविश्य एकस्मिन् कोणे निलीय उपविष्टवान्। तस्मिन् दिने राधा पूरिकाः, पायसं, लड्डुकानि च सज्जीकृतवती। इक्षुदण्डम् आनीय इक्षुरसं सज्जीकृतवती। सर्वस्य खादनस्य अनन्तरं सर्वाणि पात्राणि प्रक्षाल्य गृहं तथा व्यवस्थापितवती यत् तया कृतं पत्या किमपि न ज्ञायेत। शिवशरणः गृहे प्रवृत्तं सर्वं दृष्ट्वा विना शब्दं गृहात् निर्गतवान्। किञ्चित् कालानन्तरं पादे एकां वस्त्रपट्टिकां बद्ध्वा खञ्जन् दण्डसाहाय्येन गृहं प्रत्यागतवान् च। एतद् दृष्ट्वा राधा आतङ्केन पृष्टवती, भवतः पादस्य किम् अभवत् इति। अहो, सर्पः माम् अदशत् इति अवदत् शिवशरणः। कीदृशः सर्पः सः? किं पादे शोथः जातः? किं महती वेदना बाधते? इति राधा पृष्टवती। सः सर्पः तावत् दीर्घः आसीत् यावत् दीर्घः आसीत् भवत्या आनीतः इक्षुदण्डः। भवत्या कृतं लड्डुकम् इव मम पादः स्फीतः अस्ति। भवत्या सज्जीकृतं पायसम् इव मम मुखम् उष्णतायुक्तम् अस्ति इति शिवशरणः अवदत्। पतिः मया कृतं सर्वं ज्ञातवान् इति ज्ञातवती राधा नितरां भीता। तस्याः मुखं कान्तिहीनं जातम्, शरीरे स्वेदः उत्पन्नः। तदा शिवशरणः हसन् उक्तवान्, राधे, भीतिः मास्तु,
दोषः मम एव। अनुकूल्ये सत्यपि नीरसाहारस्य सेवनं शरीरस्य शोषणं वा न युज्यते। धनसम्पादनस्य उद्देशः सुखं प्राप्तव्यम् इत्येव खलु। अद्य आरभ्य मदर्थम् अपि रुचिकरं पाकं मधुराणि भक्ष्याणि च सज्जीकरोतु इति। कथा समाप्ता।